समेते विश्वतस्वनोष्टियं भवावादस्य संगते क्षीरेण स्नपायामि सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवेनाति भवे भवस्व माम् रावणो अकारशं जिष्णोरश्वस्य वाचिनः सुरभिनोमुखाकरप्रणापयामि वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः सूर्यस्य रश्मिभिः आज्येन स्नपयामि ॐ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यः माध्वीर्नः सन्तोषधीः मधुनक्तं तोषसि मधुमत्पार्थिवकुम्भजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुभागं मधुना स्नपयामि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरं मधुस्नानं समर्पयामि मधुस्नानानन्तरे शुद्धोदकस्नानं शर्करया स्नपयामि ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिब्रह्मणोऽधिपतिब्रह्मा शिवो मे अस्तु सदाशिवो याः फलिनीर्या फलापुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूदास्तानो मिञ्चन्तुं हसः ॐ अपैतुमुक्तिर्मुदं न आगं वैवस्वतो नो अभयं कृणोतु कर्णं वनस्पतेरिवाभिनः शीयतागं वयस्य च दानस्य चीपदेषु हते इन्द्रेण युजानिसूषन्तवागदो वशं गोमन्तमश्विनं सहस्रं मेधादो अष्टकन्याश्रवो विश्वारुतेन मित्रा वरुणासचेते वस्त्रयुद्धं समर्पयामि प्रदायकाय नमः ॐ भवाय देवाय नमः ॐ शर्वाय देवाय नमः ॐ ईशानाय देवाय नमः ॐ पशुपतेर्देवाय नमः ॐ देवाय नमः ॐ रुद्राय देवाय नमः ॐ भीमाय देवाय नमः ॐ महादेवाय नमः ॐ भवस्य देवस्य पत्नी नमः ॐ सर्वस्य देवस्य पत्नी नमः ॐ ईशानस्य देवस्य पत्नी नमः ॐ पशुपतेर्देवस्य पत्नी नमः ॐ उग्रस्य देवस्य पत्नी नमः ॐ रुद्रस्य ॐ प्राणाय स्वाहा वानाय स्वाहा यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा